एवे तक्कुं सर्वं जतभूतं च भाव्यं वा उतामृतुष्ये सानो जदन्नेनातिरोहति एतापास्य महिमातो जायौ जगुरुगः पादुत्वा भूतादिपादस्यामृतं दिवि त्रिपादुर्व उदय गुरुगः पादुत्वा भूतादिपादस्यामृतं दिवि त्रिपादुर्व उदय गुरुगः पादुजेह भवगुणः तदोर्वं विक्रान्तादनादने अभिगतो विराजजायत विराजो अजगुरुगादजातो अजस्यवशागो विमतो गुणा तस्माद्या सर्वभूता दं प्रगतार्यं पशुतां जगरे वायुव्यानारण्यागाम्याचरे तस्माद्या सर्वभूतरेजः गामाञ्जिरे छन्दागुंसिरे तस्मात् अजायत तस्मात् स्वा अजायन्तरे केजो मया ततः गावो हस्तिरे तस्मात् जाता अजामयः तञ्जयमयं भोक्षन् कुरुकञ्जातमतः तेन देवा अयजन्त दास्यादिगच्छति जगोकं यदतुः प्रतिदावकपयन्नामुखं किमस्यासेत् किं बाहुनूरो पादावशीरे ब्रह्मरूपमुखमासे बाहुराजन्यः ऊरो तस्यैशाब्दाकुं लोतो अजायत चन्द्रमा मनसो जातको दोषो अजायत श्रोताद्वार्षप्राणसमुखाग्निरजायत आशीरं कर्षकुं कृष्णो द्योतमवदताभ्यां भूमदिता श्रोत्रातता लोकान्यकपयन्नः यद्भूर्गेण हविका देवास्य मदन्वता वदन्तो जाते राज्यग्निर्महिमः सरसभिः दत्तास्यासन् दत्तसमिदागताः देवानाद्यन्तन्वाना अवदन् गुरुकं पशुमाज्येतयमयजन्त देवास्तानि धर्माणि वर्तमान्यासन्ना तेरनाकं महिमानः पूर्वे साध्याः सन्ति देवः राधे।